नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। गतकक्षायाम् अस्माभिः षष्ठीविभक्तिपर्यन्तं तत्पुरुषसमासस्य सामान्यप्रभेदाः दृष्टाः। तत्र वस्तुतः द्वितीया इति आरभ्य अस्माभिः दृष्टमासीत्। तद् पुनः एकवारं दर्शयामि। अत्र प्रथमा तत्पुरुषसमासः त्यक्तः आसीत्, सः अद्य पठिष्यते। द्वितीया तत्पुरुषसमासः यत्र श्रुतातीतपतित इत्यादिभिः सुबन्तैः सह द्वितीयान्तं सुबन्तं समस्यते। तृतीयान्तम् अपि दृष्टं। तृतीया तत्पुरुषसमासः, चतुर्थी तत्पुरुषसमासः, पंचमी तत्पुरुष तथा षष्ठी। षष्ठी इत्यस्य षष्ठी एव सूत्रमस्ति, तद् अधीतम्। उदाहरणानि बहूनि सन्ति। तत्र अभ्यासार्थम् एकमेकं पृच्छामि। भवन्तः समस्तपदस्य रूपं वदन्तु। वचसः तत्तु क्लेशाय भवति। आत्मनः ज्ञानम् अस्य उदाहरणम्, अस्य समस्तपदं किम्? आत्मज्ञानम्। आत्मज्ञानम्, आत्मनः ज्ञानम्, आत्मज्ञानम्। इतोपि ब्रह्मणः विचारः, ब्रह्मविचारः। राज्ञः धानी, राजधानी। राजधानी। परमात्मनः भक्तिः, परमभक्तिः। किं? परमात्मभक्तिः। परमात्मभक्तिः। स्वामिनः सेवा, स्वामी सेवा। स्वामी सेवा। चेतसः वृत्तिः, चेतवृत्ति। तत्र चेतस् इति सकारान्तः, तस्य ओत्वं तत्र सकारस्य ओ भवति, चेतो वृत्तिः। तपसः वनं, तद्वत् तपोवनं भवति। तपस् इति शब्दः सकारान्तः, सकारस्य ओकारः इत्यादिकं भवति। तपोवृत्ति, तपोवनम् इति। मनसः विकारः, मनोविकारः। चेतसः प्रसादः, चेतोप्रसादः। प इति फ वर्तते खलु, तत्र विसर्गः भवति वा? विसर्गस्य अथवा सकारस्य उत्वं भवति वा? न भवति खलु। चेतः प्रसादः इति भवति, सकारस्य विसर्गः। वचसः प्रयोगः, वचः प्रयोगः, समीचीनम्। अश्वस्य घासः, नृणां पतिः, नृपति। भुवः पतिः, गृहस्य स्वामी, गृहस्वामी। समीचीनम्। एतत् सर्वं षष्ठी तत्पुरुषसमासः अनेन स्वीक्रियन्ते। अधुना वस्तुतः षष्ठी इति सूत्रे किम् उक्तमासीत्? षष्ठी समर्थेन सुबन्तेन सह समस्यते। यत्किमपि समर्थम् अग्रे सुबन्तं वर्तते, तेन सह षष्ठ्यन्तसुबन्तं तस्य समासः भवति, तावदेव अर्थः। विशेषणं किमपि न, सर्वत्र अयं समासः कर्तुं शक्यते। अस्तु, इदं सूत्रं वयं पश्यन्तः आस्म खलु। पूर्वापराधरोत्तरमेकदेशिनैकाधिकरणे, क्षम्यतां, पूर्वापराधरोत्तरमेकदेशिनैकाधिकरणे इति सूत्रमस्ति। सूत्रस्य कः अर्थः? अवयविना सह पूर्वादयः समस्यन्ते। एकत्वसंख्याविशिष्टश्चेत् अवयवी। षष्ठीसमासापवादः पूर्वं कायस्य पूर्वकायः, अपरकायः, एकाधिकरणे किं पूर्वच्छात्राणाम् इति एतावता वृत्तिः वर्तते।
अधुना सूत्रं किम् अस्ति, सूत्रे कति पदानि सन्ति तत् सर्वदा स्मर्तव्यम्। अत्र पूर्वापराधरोत्तरम् एकदेशी एकदेशिना एकाधिकरणे इति स्मर्तव्यम्। पूर्व अपर अधर उत्तर इति प्रथमा विभक्ति एकवचनं वर्तते। समाहारद्वन्द्वं कृत्वा पूर्वं च अपरं च उत्तरं च अधरं च उत्तरं च पूर्वापराधरोत्तरम् इति रूपं साधितं। प्रथमा विभक्ति एकवचनं। प्रथमा निर्दिष्टं किमस्ति? पूर्व अपर अधर उत्तर। यस्य प्रथमया निर्दिष्टः अस्ति सूत्रे तस्य किं भवति? उपसर्जनसंज्ञा भवति। उपसर्जनत्वात् प्राक् प्रयोगः भवति इति सर्वदा स्मर्तव्यम्। अधुना एतत् स्मृत्वा अग्रे गच्छामः। षष्ठी इत्यस्मिन् सूत्रे षष्ठी इति पदस्य प्रथमा विभक्ति आसीत् इति कृत्वा यद्यत् षष्ठ्यन्तं पदम् आगच्छति तस्य तस्य किं भवति स्म? प्राक् प्रयोगः भवति स्म। गृहस्य स्वामी गृह इति पदं प्राक् प्रयुक्तं। तद्वत् रामभक्तः रामस्य भक्तः राम इति षष्ठ्यन्तं तस्य प्राक् प्रयोगः कृतः आसीत्। अत्रापि मया प्रश्नः एवं पृष्टः आसीत्, पूर्वं कायस्य। अत्र कायस्य इति पदस्य षष्ठी इत्यनेन समासः प्राप्नोति, किन्तु इदं सूत्रम् अग्रे पठ्यते। सूत्रं वदति पूर्वापराधरोत्तरमेकदेशानैकाधिकरणे इत्यनेन किं भवति? षष्ठी इति सूत्रस्य अपवादं करोति इदं सूत्रम्। अस्मिन् सूत्रे पूर्वापर अधर उत्तरम् एतेषां प्रथमा विभक्ति अस्ति। प्रथमा निर्दिष्टत्वात् यत्किमपि पदं पूर्वम् आगच्छति उत अपरम् आगच्छति उत अधरम् उत्तरं यत्किमपि तस्य पदस्य सर्वदा प्राक् प्रयोगः कर्तव्यः इति। अधुना एतावता स्थापयन्तु मनसि। पुनः एतत् सूत्रं नाम द्वितीयां विदधाति प्रतिपादयति उत तृतीयाम् उत षष्ठी उत प्रथमां तत्सर्वदा स्मर्तव्यम्। अयं विधिसूत्रम् अस्ति। अस्य समासस्य एकः प्रकार एकदेशी समास इति अपि तस्य नाम वर्तते, अथवा बहुधा प्रथमा तत्पुरुषः इति उच्यते अयं समासः। प्रथमा तत्पुरुषः यत् रेड् मध्ये स्थापितः आसीत् खलु सः एव प्रथमा तत्पुरुषः। किन्तु अन्येषां समासानां तत्र द्वितीया श्रुतातीतपतितगतात्यस्ता प्राप्तापन्नैः, तृतीया तत्कृतार्थेन गुणवचनेन इत्यादिषु सूत्रेषु तत्र द्वितीया तृतीया चतुर्थी पंचमी सप्तमी इत्यादि शब्दानां साक्षात् प्रयोगः भवति इति कृत्वा द्वितीया तत्पुरुषसमासः तृतीया तत्पुरुषसमासः इति सर्वम् उच्यते। किन्तु तत्र तथा सूत्रं नास्ति यस्मिन् सूत्रे प्रथमा इति पदम् उपयुक्तम् इति कृत्वा केचन वदन्ति अयं प्रथमा तत्पुरुषसमासः अस्ति, किन्तु केचन वदन्ति न अयं प्रथमा तत्पुरुषः नास्ति, यतोहि तत्र प्रथमा इति पदस्य निर्देशः नास्ति। एतावता स्पष्टं। किन्तु व्यवहाराय अयं प्रथमा तत्पुरुषः इति उपयुज्यते। केचन वदन्ति केचन न वदन्ति इति अर्थः। Sir, can you please repeat, because it was like the background noise was too much, so couldn't hear properly. Oh, okay. So actually what happens, there are two opinions. Few of wise people, they say this is called Prathama Tatpurusha. And some of them say this is not Prathama Tatpurusha. Why? Because if you see Dvitiya, Tritiya, Chaturthi, in sutras you will find directly Dvitiya Tatpurusha, Dvitiya Shatatita Patita, Tritiya Tatkruten, Tatkrutarthena Gunavachanena, Chaturthi Tadarthartha Balihita Sukharakshita. There you will find directly Dvitiya, Tritiya, Chaturthi, etc. etc. That's how they are called Dvitiya Tatpurusha, Tritiya Tatpurusha, Chaturthi Tatpurusha. But specifically for Prathama, there is no word, Prathama word is used in any sutra. So this cannot be called as Prathama. This is another opinion. But
if you look at this sutra, there purva paradharottaram, this is in prathama vibhakti. Even though there is not prathama nirdeshah, prathama sakshat prathama pada is not used, but still this can be considered as prathama tatpurusha samasa. This is the actually their opinion. तो इसको क्या कहेंगे हम? प्रथमा तत्पुरुष ही कहेंगे व्यवहार के लिए. लेकिन कोई वहां प्रथमा पद न होने के कारण ये नहीं हो सकता, ऐसा भी किसी का मत है. लेकिन व्यवहार में अभी जब भी हम तत्पुरुष समास पढ़ते हैं तो इसको प्रथमा तत्पुरुष ऐसा ही व्यवहार किया जाता है. ठीक है. अभी ये वाला जो सूत्र है ना, ये वाला सूत्र षष्ठी का अपवाद करता है. षष्ठी का अपवाद करता है. षष्ठी समास अपवादः, षष्ठी समासस्य अपवादः, षष्ठी समास अपवादः. ठीक है. अभी इसमें से ये 2-3 पद समझ लेते हैं. पूर्व पद क्लियर है, अपर, अधर, उत्तर, ये पद तो क्लियर है. एक देशी इत्यस्य कः अर्थः? एकदेशी भवन्तः अधुना तर्कशास्त्रं तर्कसंग्रहं पठन्ति. तर्कसंग्रहे तत्र द्रव्य गुण इत्यादिकं सर्वं भवद्भिः पठितं. गुणः सर्वदा कुत्र निवसति? द्रव्ये भवति खलु. इति कृत्वा गुण इति एकदेशः वर्तते, तथा द्रव्य एकदेशी वर्तते. सरल भाषया प्रतिपादयामि. एकदेशः इत्यस्य अर्थः भवति अवयवः, तथा एकदेशी इत्यस्य अर्थः भवति अवयवी. फॉर एग्जांपल, द ब्रांच ऑफ ट्री इज कॉल्ड अवयव, अ पार्ट ऑफ द ट्री, एंड होल ट्री इज कॉल्ड अवयवी, एकदेशी. एकदेशः यस्मिन् वर्तते सः एकदेशी. तथैव गीतायाम् उच्यते खलु शरीरी. शरीरम अस्य अस्ति इति शरीरी. और टू मेक इट वेरी सिंपल, हस्तः अस्ति खलु, हस्तः अवयवः. हस्तः कस्य वर्तते? शरीरस्य वर्तते अथवा मम वर्तते? अत्र वेदान्तं न योजयामः. मम वर्तते अथवा शरीरस्य वर्तते चेत् शरीरम इति अभूत् अवयवी, एकदेशी. तथा हस्तः किम् अभूत्? अवयवः, एकदेशः इति सर्वं साधु. अधुना पूर्व, अपर, अधर, उत्तर, these are called अवयव, these are called parts, the parts of something, right? Purva means the front part of something. It can be the front of body. पूर्वकायस्य इति famous उदाहरणं खलु पूर्वकायः. So कायस्य पूर्वं, the front part of body is called पूर्वकायः. In the similar way, अपरकायः, उत्तरकायः, उत्तर above part, adhara below part of body, etc., etc. Apara means back part of body. So now these purvadayah are called avayava vachakaah. And those avayava vachak shabdaah subantaah samasyante समर्थैः पदैः समस्यन्ते इति अर्थः. अधुना पश्यन्तु. षष्ठी इति समासं यदि भवन्तः अवगच्छन्ति, वृक्षस्य शाखा. अत्र यत् अवयव अवयवी अत्र यत् सम्बन्धः वर्तते तत्रापि षष्ठी विभक्ति प्राप्नोति. विभक्ति न, षष्ठी तत्पुरुषः समासः तत्रापि प्राप्नोति. कथं? वृक्षस्य शाखा. शाखा इति अवयवः वर्तते. वृक्षः इति अवयवी वर्तते. अवयवी अवयव इत्यत्र समासः भवति षष्ठी. वस्तुतः वृक्षस्य शाखा, वृक्षशाखा. राज्ञः हस्तः. षष्ठी इति सूत्रेण तत्र षष्ठी तत्पुरुष समासः भवति. तद्वत् अत्र पूर्वं कायस्य पूर्वम् अत्रापि किं भवेत्? षष्ठी इति सूत्रेण समासः भवेत्, षष्ठी तत्पुरुष समासः भवेत्. किंतु अस्मिन् सूत्रे किम् उक्तं? यदि पूर्व इति शब्देन सह समासः वर्तते, यदि अपर इति शब्देन समासः वर्तते, यदि उत्तर अधर एतैः शब्दैः सह समासः यदि अस्ति चेत् तत्र प्रथमा तत्पुरुष समासो भवेत् इति अर्थः.
अस्तु, तत् कथं साधयामः अत्र पश्यामः। कायस्य पूर्वम्, अत्र षष्ठी इति सूत्रं प्राप्नोति, तत् प्राप्ते सति इति सूत्रं पूर्वापराधरोत्तरमेकदेशीनैकाधिकरणे इति सूत्रेण किं भवति, षष्ठी इत्यस्य अपवादः भवति। अनेन सूत्रेण तत्र किं भविष्यति, समासः भविष्यति। अस्मिन् सूत्रे प्रथमनिर्दिष्टं पदं किम् अस्ति, पूर्वाधरा पूर्व, तत्र एकम् अपरम् एतादृशं सूत्रम् अस्ति वस्तुतः सिद्धान्तकौमुद्यां, तद् मम मनसि सर्वदा आयाति, अस्य अभ्यासः न्यूनः। पूर्वापराधरोत्तरमेकदेशीनैकाधिकरणे इदं सूत्रम्, अस्मिन् सूत्रे प्रथमनिर्दिष्टं पदमस्ति पूर्व, अपर, अधर एंड उत्तर। ओके, इफ देयर इज अ वर्ड फ्रॉम एनी ऑफ these, so that will be called as upasarjana. Now in this udaharanam, purva padam will get upasarjana संज्ञा, and that upasarjana yukta padam yat kimapi asti tasya sarvada प्राक् प्रयोगः क्रियते। केन सूत्रेण, उपसर्जनम, समास उपसर्जनम, तदेव सूत्रं वा, उपसर्जनम समास, किमपि दोषः जातः वा? प्रथमानिर्दिष्टं, क्षम्यताम्, अत्र प्रथमानिर्दिष्टं पदं भवेत् खलु। प्रथमानिर्दिष्टं समास उपसर्जनम् इति भवति, क्षम्यताम्। चेत् अधुना पूर्व इति पदस्य प्राक् प्रयोगः कृतः। काय इति शब्दः उत्तरपदे तत्र वर्तते। कायः ङस् पूर्वसु इति स्थितिः आसीत्, अधुना पूर्व काय इति स्थितिः अभूत्। तत्र विभक्तिप्रत्ययानां लोपः भवन्तः जानन्ति। अधुना स्थितिः वर्तते पूर्वकाय, ततः पुनः तत्र सुप्रत्ययानां तत्र उत्पत्तिः भवति, स्वादि उत्पत्तिः भवति। बाय स्वौजस्मौ चष्टाभ्यां बीजगेभ्यां बेजगसिम्भ्यां बेजगसोसां योसुप् अनेन। अधुना कायः इति शब्दः पुल्लिङ्गे आयाति इति कृत्वा तत्र परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इत्यनेन काय इति पुल्लिङ्गत्वा तत्र पुल्लिङ्गस्य स्वादिप्रत्ययानाम् उपयोगः कर्तव्यः। सु इति आयाति, पूर्वकाय प्लस् सु इति स्थितिः, तस्य सकारस्य स्थाने ससजुषो रुः इत्यनेन रु भवति। पूर्वकाय र इति स्थितिः, ततः रकारस्य स्थाने खरवसानयोर् विसर्जनीयः पूर्वकायः इति रूपं साध्यते। अधुना अत्र यदि संशयः अस्ति चेत् प्रष्टव्यः, नास्ति चेत् अग्रे सरामः। अन्म्यूट् कृत्वा वदन्तु। नास्ति खलु? अपरकायः द बैक पार्ट ऑफ द बॉडी, अधरकायः बिलो पार्ट ऑफ द बॉडी, and उत्तरकायः means the above part of the body. Okay, now in this sutra ekadhikarane this padam has been used. Ekadhikarane, why do you want to use ekadhikarane padam in this sutra? Just say पूर्वापराधरोत्तरमेकदेशिना समस्यते, just say like that. एकदेशिना नाम अवयविना सह, एकदेशिना सह पूर्व, अपर, अधर, उत्तर, these padas will get samasa. Say like that. Why do you want to use ekadhikarane? So that is the shanka. Now again they are saying ekadhikaranam means what? Whatever is the avayavi vachaka shabda, avayavi ekadeshi, okay, that should be ekadhikarane. That should be singular, not plural. For example, प्रति उदाहरणं दीयते, पूर्वछात्राणां, पूर्व the front part or the part of chhatra, but chhatra there is not one chhatra, there are many chhatra. That is not ekadhikaranam, that is vyadhikaranam, there are many. So if there is a ekadhikaranam,
then only there will be samasa, samasta padam you will see. If there are many adhikaranas, if there are many front part of many chatras, that cannot be, there samasa cannot happen. That is the idea. So for example, पूर्वम अथवा पूर्वः छात्राणाम इति उदाहरणं दीयते. अत्र छात्राणाम इति एकदेशी वर्तते. एकदेशः अस्य अस्ति इति एकदेशी. एकदेशी मीन्स व्हाट? अवयवी. छात्रः इज अवयवी. बट हियर छात्राणाम they are used in plural. एक अधिकरणं नास्ति. मेनी अधिकरणास् आर देयर. बहुत्वात् तत्र समासः न भवति इति अर्थः. पूर्व छात्रः इति समासः कर्तुं न शक्यते अत्र. तस्मात् तत्र बहुत्वात् इति अर्थः. अस्तु, अयं प्रथमा तत्पुरुषः अत्र समाप्तः. तस्य एकम् उदाहरणम् अहं वदामि. कुत्र अस्य प्रयोगः क्रियते? बहुत्र शास्त्रेषु सर्वत्र क्रियते. एकम् उदाहरणं, प्रसिद्ध उदाहरणं, यदि भवद्भिः अभिज्ञानशाकुन्तलम् अधीतं वा केनचित्? केनापि न? अरे अरे अरे, तत्र अभिज्ञानशाकुन्तलस्य अयं सप्तमः श्लोकः वर्तते. वस्तुतः दुष्यन्तः तस्य मन्त्रिणा सह यदा वनं प्रविशति, तपोवनं प्रविशति, तपसः वनं, तपोवनं प्रविशति, तदा सः मृगायां कर्तुं तत्र इच्छति. मृगां कर्तुं नाम बाण इत्यादिकं स्वीकृत्य मृगाणां हननम् इत्यादिकं कर्तुं राजानः प्रवृत्तिः सर्वदा भवति. राज्ञः प्रवृत्तिः सर्वदा भवति. अयमपि बाणं स्वीकृत्य सारथिं वदति, भवान् रथं चालयतु, अहं तस्य वेधं अथवा तं मृगं हन्मि इति. यदा सः मृगः तद् जानाति सः राजा मां मारयिष्यति, तदा सः पलायनं करोति. मृगः पलायनवेलायां तस्य गतिः कीदृशी वर्तते तस्य वर्णनं कालिदासेन कृतः. ग्रीवाभङ्गाभिरामं मुहुः मुहुः अनुपतति स्यन्दने बद्धदृष्टिः. नाउ अस्य दृष्टिः, बद्धदृष्टिः is there where? स्यन्दने. Now that mriga is looking at that ratham and he is running. That mriga is running. Muhuhu muhuhu anupatati, again and again. And what he looks very beautiful. Griva bhanga viramam means he just turns back his neck and looks at that ratham. So he is looking very beautiful. Paschat ardhena pravishtah sharapatana bhayat bhuyasa purvakayam. Means what does he do? I will, whenever we will see Abhijnana Shakuntalam, I am planning to take that also. So whenever he is afraid of Sharapatana. Now here you can use Panchami Tatpurusha also, and in Sendane Baddha Drishti Tatra Saptami Tatpurusha इत्यादिकं सर्वम् उपयोक्तुं शक्यते. भवन्तः अत्र अभ्यासं कुर्वन्तु. Sharapatana तत्रापि समासः भवति. एतत् सर्वं. Now what he is thinking? He is thinking that he is going to throw the arrow on me. He wants to kill me. So he is running very quickly, very fastly. And what does he do? There are two padas, four padas. So now he is running so fast. His पूर्वकायः is getting, it is, जो पूर्वकाय होता है ना, वो अगले वाले काय में मिक्स हो रहा है, मतलब एक हो रहा है. ऐसा कैसे एक्सप्लेन करूँ ये वाला? पश्चात न तत्र किमपि मिसिंग वर्तते वा? पश्चादर्धेन पश्चादर्धेन अत्र एकवारं दृष्ट्वा वदिष्यामि. निमेषमेकं. ग्रीवाभङ्गाभिराम गूगल स्वामिनः शरणागति कर्तव्या भवति. अत्र वर्तते. ओहो, पश्च अर्धेन भूयसा इति वर्तते. पश्चार्धेन भूयसा पूर्वकायं प्रविष्टः. शरपतन भयात् तस्य भीतिः मनसि वर्तते. तस्य शरपतनस्य पश्चार्धेन भूयसा पूर्वकायं सः भवति. अस्य अर्थः कथं प्रतिपादितः?
अतः देहस्य पश्चिमार्धं पश्चिमभागः पश्चिमार्धं यः यावत् शक्यं सः पूर्वार्धे प्रवेशयति इति अर्थः. Back part is adding into, not adding, what is the particular word for that? प्रवेशति, निमज्जयति, एकत्रित कर रहा है, ऐसा अर्थ. तत्र पूर्वकायं पूर्वस्य कायं, the front part of body is getting mixed up. No, the back part of body is going to get mixed up with purvakaya. That is the idea. Purvakayam pravishtah iti. Then darbha leadha darbaihi ardhavalidaihi. So now that mruga was eating grass etc, and because of shrama vivrutta mukha bhramshibihi. Now what is happening? Because of shrama he is running, so tasya mukhat, tasya vivrutta mukhat, vivruttam udghatita mukhat bhramshibihi lidaihi, that grass was falling down from his mouth, and kirna vartma, that path is kirna. So now in that path everywhere Raja can see that darbha etc. Paschad udagra plutatvat viyati bahutaras toka murvyam prayati. This is how he is running. He is not touching even earth. In that vega he is going. That was the shloka from. I have to study that before explaining. Next time I will prepare. Adharam parvatasya adhara parvatah uttaram deshasya uttara deshah, the north part of country. So purva means front, apara means near, or actually back. Adhara means lower and uttara means upper part. Okay. Now one more samasah. Ardham napunsakam iti sutram vartate. Samaunshavacha ardha shabdah. समांशवाची अर्ध शब्दः नित्यं क्लिवे स प्रागवत् समस्यते. अर्धं पिप्पल्याः अर्ध पिप्पली. अत्रापि तद्वदेव ज्ञातव्यम्. अयमपि एकदेशी समासः वर्तते. प्रथमा तत्पुरुषः अस्यापि नाम वर्तते. अत्र अर्ध इति शब्दस्य अर्थद्वयं भवति, सर्वदा स्मर्तव्यम्. यदि अर्धः शब्दः पुल्लिङ्गे अस्ति चेत् तस्य अर्थः किं? द पार्ट, द पीस, द खण्ड इति अर्थः भवति अर्ध शब्दस्य. अभागः, कश्चित् भागः इति अर्थः. बट व्हेनेवर दैट अर्ध शब्द इज यूज्ड इन नपुंसकलिंग, दैट टाइम अर्धम इति शब्दस्य अर्थः भवति द इक्वल पार्ट, द हाफ ऑफ समथिंग. देयर इज अ डिफरेंस. अर्धः इत्यस्य अर्थः द सम पार्ट ऑफ दैट पर्टिकुलर ऑब्जेक्ट, एंड अर्धम नपुंसकलिंगे यदा उपयुज्यते तदा हाफ पार्ट ऑफ दैट थिंग, दैट ऑब्जेक्ट इति अर्थः. अर्धः मीन्स पार्ट and ardham means the equal part of something, equal half. Okay, now here the word ardha is neuter when it means exactly the equal part or the bisection. अर्थः सूत्रस्य अर्थः किं? नित्य नपुंसकलिंगे विद्यमानः यः अर्धशब्दः तस्य अर्धशब्दस्य एकत्व संख्या विशिष्ट अवयवी वाचक सुबन्तेन विकल्पेन समासः भवति. अर्थः समानमेव, अर्धशब्देन सह तत्र समासः करणीयः इति अर्थः. कथं भवति पश्यामः. अर्धं पिप्पल्याः, अर्धम पिप्पल्याः. नाउ whatever was the previous sutra, purva, apar, उत्तर, adhar, that those words were in prathama vibhakti. So that is how prathama tatpurusha samasa we gave the name. Here also ardham is in prathamanta. So now prathama tatpurusha it will be called, and ardham will get upasarjana sojnya. उपसर्जन संज्ञा यहाँ प्राक् प्रयोगः भवति. प्रथमा निर्दिष्टम् उपसर्जनं प्राक्. चेत् अधुना किं स्थितिः? अर्धं पिप्पल्याः इत्यस्य अर्ध प्लस सु पिप्पली प्लस ङस् इति षष्ठ्यन्तं पदम्. अर्धम् इत्यस्य प्राक् प्रयोगः. अर्ध पिप्पली सुबन्ता प्रत्ययानां लोपः भवति तत्र.
सुपो धातु प्रातिपदिकयो अनेन लोपः अवशिष्यते किम् अर्धपिप्पली पुनः स्वादि उत्पत्ति भवति अर्धपिप्पली सु सु इत्यस्य अत्र ससजुषो रुः न भवति अत्र तत्र सकारः अवशिष्यते हलङ्ग्याभ्यो दीर्घा सुतीसि पृक्तं हल् लुप्यते इति उच्यते दीर्घ यदि शब्दः कश्चन अस्ति अर्धपिप्पली इति दीर्घः तस्मात् दीर्घशब्दात् यदि सुप्रत्ययः आयाति तस्य हल् लुप्यते सः सकारः लुप्यते किम् अवशिष्यते अर्धपिप्पली इति अवशिष्यते पिप्पली नामक एका लता वर्तते या वनस्पति वर्तते तस्याः अर्धम् इति अर्थः यदि नपुंसकलिङ्गे अस्ति चेत् अयं समासः भवति अर्धपिप्पली अयं समासः भवति प्रथमा तत्पुरुषः भवति यदि तत्र अर्धशब्द पुल्लिङ्गे उपयुज्यते तदा तु प्रथमा तत्पुरुषो न भवति तदा किं भवति षष्ठी तत्पुरुषः भवति पिप्पल्याः अर्धः तत्र समस्तपदं किं भविष्यति पिप्पल्यर्धः पिप्पली इति पदं पूर्वं पदं भविष्यति तस्मात् षष्ठी इत्यनेन षष्ठ्यन्त यत् पदं भवति तस्य उपसर्जनसंज्ञा उपसर्जनस्य प्राक् प्रयोगो कृत्वा पिप्पल्यर्धः इति अर्थः द सम पार्ट ऑफ पिप्पली and here ardha pippali means exact half part of that pippali meaning wise there is a difference and even you will see ardha padam if it is used before that is called prathama tatpurusha if pippalyardah pippali shabda if you are saying in purva pada that would be shashti tatpurusha you were asking something so that word we use ardhangini so ardha shabd ka wahan kya arth hai you say now if there is ardha shabda you are looking in first part of that samasa so that is the exact half part of the body anga ardhangini actually ardhangini means now you can take that also ardha angini ardham angini so यहाँ अर्ध शब्द का मतलब अर्थ होता है नपुंसक अभी बताया राइट नपुंसक अर्थ है ना शब्द दो प्रकार के हैं अर्थ शब्द दो लिंगों में आते हैं जब वो नपुंसक लिंग में आता है उसका अर्थ क्या होता है एग्जैक्ट हाफ जब वो पुल्लिंग में आता है वो शब्द अर्ध शब्द तो उसका अर्थ क्या होता है द पार्ट ऑफ समथिंग उसमें पार्ट वो कौन सा भी पार्ट हो सकता है थोड़ा सा हिस्सा और अर्धम नपुंसकलिंग में जब आता है तो एग्जैक्ट हाफ ऐसा अर्थ है दोनों में डिफरेंस है कि नहीं तो अर्धांगिनी में जो आएगा अर्ध शब्द उसका मतलब क्या होगा एग्जैक्टली हाफ पार्ट ऑफ द बॉडी जी उसको अर्धांगिनी बोलेंगे एग्जैक्ट हाफ ऑफ हस्बैंड तो सम है ना इक्वालिटी वहां भी आ जाती है दोनों है वगैरह वगैरह वहां अर्धम मतलब एग्जैक्ट हाफ शी इज द ओनर ऑफ एग्जैक्ट हाफ संपत्ति अंगम शिव पार्वती परमेश्वरौ वयं यदा पश्यामः तं पार्वती परमेश्वरं तदा अस्य उदाहरणं द्रष्टुं शक्यते पार्वती किम् अस्ति अर्धांगिनी वर्तते इति अयं प्रथमा तत्पुरुषः अत्र समाप्तः अधुना अवशिष्टः सप्तमी सप्तमीं पञ्चनिमेषेषु वयं समापयामः सप्तमी शौण्डैः सप्तम्यन्तं शौण्डादिभिः प्राग्वत् समस्यति इति अर्थः सुबन्तैः सह समस्यति इति अर्थः किन्तु अत्र किं ज्ञातव्यं शौण्डादि इति कश्चन गणः वर्तते तस्मिन् गणे एते शब्दाः शौण्डः धूर्तः कितवः व्याडः प्रवीणः संवित् अंतर अधि पटु पंडितः चपलः निपुणः एते सर्वेपि शब्दाः आगच्छन्ति एतैः शब्दैः सह
सुबन्तपदं समस्यते इति अर्थः। किन्तु अस्य अर्थः कः? शौण्ड, धूर्त, कितवः, व्याडः। इट मीन्स एक्चुअली द एक्सपर्ट बट नॉट गुड वे। यदा वयं शकुनिं मनसि चिन्तयामः, he was an expert but there was some negativity. But when we see panditah, nipunah, pravinah, there is a positive meaning of that word. Shaundah also means expert, panditah also means expert, but meaning wise little bit change you can see. Okay, so whatever is there, either shaunda shabda or pandita shabda, samasa is going to happen, and that samasa is called tatpurusha samasah. Okay, so saptamyantam yat padam kimapi vartate shastreshu panditah shastreshu nipunah, that saptamyanta padam shaundadiभिः सह प्राग्वत् समस्यते इति अर्थः। समस्यते उदाहरणं किं दीयते? अक्षेषु इति सप्तम्यन्तं पदं, सप्तम्यन्तं पदं शौण्ड इति शब्दैः सह समस्यते। तेन रूपं किं साध्यते? अक्षशौण्डः इति भवति। सप्तमी इति प्रथमान्तम् अस्ति इति कृत्वा सप्तम्यन्तं यत्किमपि पदं वर्तते तस्य उपसर्जनसंज्ञा, उपसर्जनसंज्ञायाः प्राक् प्रयोगः अक्ष शौण्डः इति रूपं साध्यते। कथं भवति? प्रक्रियां तु समानमेव, अर्थं पश्यन्तु। अक्षेषु शौण्डः, वन हू इज स्किल्ड इन डाइस, प्लेइंग डाइस। अक्षेषु शौण्डः, तत्र अनेन समासः भवति, अक्षशौण्ड इति रूपं साध्यते। कथं साध्यते? प्रक्रियां जानन्ति भवन्तः। अक्षेषु धूर्तः, धूर्तः इति शब्देन सह अपि किं भवति? समासः भवति, सप्तमी तत्पुरुषः, कनिंग इन डाइस। अक्षकितवः, अक्षकितवः गेमस्टर, राइट? हाँ, अर्थः समानः, किंतु काव्ये कुशलः अथवा काव्येषु कुशलः, काव्यकुशलः, अत्र पॉजिटिव मीनिंग यू कैन सी। काव्यकुशलः, कार्यचपलः, कार्येषु चपलः, कार्यचपलः, सभायां पंडितः, सभा पंडितः, शास्त्रेषु निपुणः, शास्त्रनिपुणः इति सप्तमी। अत्र एका अपरा पंक्ति विद्यते, अस्याः अर्थः यदि शक्यते चेत् अहं समापयामि। द्वितीया, तृतीया इत्यादि योगविभागात् अन्यत्रापि तृतीयादि विभक्तीनां प्रयोगवशात् समासः ज्ञेयः। द क्वेश्चन इज you are saying that शतातीत पतित गतात्यस्थ प्राप्तापन्नैः द्वितीया तत्पुरुष समासः भवति। what about एवं वेदं वेत्ति, वेद विद्वान् इति समस्तपदं वयं पश्यामः। तत्र वेत्ति अयं शब्दः शतातीत पतित गतात्यस्थ प्राप्तापन्नैः अत्र नागच्छति, तथापि द्वितीया तत्पुरुष समासः दृश्यते। तत् अयं समासः द्वितीया तत्पुरुष समासः कथम्? अयं प्रश्नः। यदि कुर्मः, तत्र शास्त्रेषु, शास्त्र में बहुत सारे एग्जाम्पल्स ऐसे मिलेंगे जहाँ श्रितातीत ऐसे पद नहीं मिलेंगे, जहाँ तदर्थार्थ ऐसे भी पद नहीं मिलेंगे, लेकिन वहाँ कहा जाएगा ये तत्पुरुष, चतुर्थी तत्पुरुष है, द्वितीया तत्पुरुष है, पंचमी तत्पुरुष है। उसको कैसे समझना है? वो बोलते हैं ये जो सूत्र हमने पढ़े ना, उसका योग विभाग कर दो। योग विभाग कर दो मतलब क्या कर दो? छेद कर दो, सूत्र का छेद कर दो, और वो एक सूत्र के दो सूत्र बना दो। कैसे? द्वितीया शतातीत पतित गतात्यस्थ प्राप्तापन्नैः, ऐसा एक ही सूत्र है, उसको कैसे पढ़े? द्वितीया समर्थेन सुबन्त्य समस्यते, द्वितीयांतम जो भी पद है वो समस्य समर्थ जो पद आएगा उसके साथ उसका समास हो जाएगा, और उसको क्या कहेंगे? द्वितीया तत्पुरुष समास कहेंगे। ये वाला हो गया एक अर्थ। अभी दूसरा योग विभाग करेंगे, शतातीत पतित गतात्यस्थ प्राप्तापन्नैः समर्थम सुबंतम समस्यते। ठीक है, तो जितने भी बाकी उदाहरण आपको देखने को मिलेंगे, इनके अलावा वो भी द्वितीय तत्पुरुष समास कहलाएंगे इस सूत्र से, द्वितीय सूत्र से। योग